मृत्युहरण नारायणं सहस्राक्षं पद्मनाभं पुरातनं ऋषिकेशं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति गोविन्दं पुण्डरीकाक्षा अनन्तमजमव्ययम् केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति शङ्खचक्रधरं देवं छत्ररूपिणमव्ययम् अधोक्षजं करिष्यति वाराहं वामनं विष्णुं नारसिंहं जनार्दनं माधवं च करिष्यति पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति सहस्रशिरसादेवं व्यक्ताव्यक्तं सनातनं ಮಹಾಯೋಗಂ ಪ್ರಪನ್ನೋಸ್ಮಿ ಕಿಂ ಮೇ ಮೃತ್ಯು ಕರಿಷ್ಯತಿ ಇತಿ ಶ್ರೀ ಮೃತ್ಯುಹರಣ ನಾರಾಯಣ ಸ್ತೋತ್ರಂ ಸಂಪೂರ್ಣಂ ಧನ್ಯವಾದಗಳು